ಜಗದ್ಗುರು ಶ್ರೀ ಶಂಕರಾಚಾರ್ಯರು ಬರೆದಿರುವಂತಹ ಹನುಮತ್ ಪಂಚರತ್ನ ಸ್ತೋತ್ರವನ್ನು ಪಠಿಸಿ ಹನುಮಂತನ ಕೃಪೆಗೆ ಪಾತ್ರರಾಗೋಣ ಹನುಮತ್ ಪಂಚರತ್ನ ಸ್ತೋತ್ರವನ್ನು ಸುಲಭವಾಗಿ ಸ್ಪಷ್ಟವಾಗಿ ಹೇಗೆ ಪಠಿಸುವುದು ಅಂತ ಈಗ ನೋಡೋಣ ಬನ್ನಿ ಹನುಮತ್ ಪಂಚರತ್ನ ಸ್ತೋತ್ರಂ वीताखिलविषयेच्छं जातानन्द जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूतात्यं वातात्मजमद्य भावयेद्यं तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गम् सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदलविपुललोचनोदारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्ठमेकमवलम्बे दूरीकृतसीतार्तिप्रकटीकृतराम वैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम पातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानमकुलकुमुदरविकरसदृक्षम् दीनजनावनदीक्षं पवनतपपाकपुञ्जमद्राक्षम् एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग्भवति श्रीराम भक्ति भाग्भवती श्रीराम भक्ति भाग्भवती इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमत् शङ्करभगवत्कृतौ हनुमत्पञ्चरत्नं सम्पूर्णं धन्यवादः मन वीडियोगे सिगोणा